संशय यं यं वापि स्मरन् भावं त्यजते यन्ते कलेवरं तं तमेवेति कौन्तेय सदा तद्भाव मयि अर्पितो बुद्धिर्मामेवैष्यसि संशय अभ्यासयोगयुक्तेन चेतसा मनुस्मृत्य सर्वस्य काले मनसा चलेन भक्त्या युक्तो योगबलेन चैव ध्रुवोर्मनेर्नामेष सम्यक् सतं परं पुरुषमुपैति दिव्यम् यदक्षरं वेदविदो वदन्ति प्रवदन्ति सर्वद्वाराणि संयम्य मनोहृदये निरुध्य च मूर्धन्योऽपि अक्षरं ब्रह्म देवात्मामनुस्मरन् यः प्रयाति तन्नाम अन्यचेता